ओम शन्नो मित्रशं वरुणः शन्नो भवत्वर्यमा शन्न इंद्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ॐ शान्ति शान्ति शान्तिः। ॐ नमो ब्रह्मादिभ्यो ब्रह्मविद्या संप्रदायकर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्थो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकालाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। ॐ नमो भगवते वैवस्वताय पृथ्वी ब्रह्मविद्याचार्याय नचिकेतस्ये च। पूर्वमन्त्रस्य एकवारम् उच्चारणं कुर्मः। अष्टादशः मन्त्रः। न जायते म्रियते वा विपश्चित् न जायते नायं कुतश्चिन्न बभूव कश्चित् नायं अजो नित्यः शाश्वतोऽयं पुराणो अजो न हन्यते हन्यमाने शरीरे न हन्यते हन्यमाने शरीरे।
एवं एतस्मिन् मंत्रे सूचितं न हन्यते हन्यमाने शरीरे अयमात्मा सर्वेषामपि देहानां शरीराणाम् अधिष्ठानमस्ति सर्वेषु देहेषु तिष्ठति सर्वत्र वर्तते प्रतिदेहं हृदये स्थित्वा एव सर्वेषामपि इन्द्रियादीनां नियमनं करोति अतः अंतर्यामी इत्यपि उच्यते। एतस्मिन् विषये एव नचिकेतसः प्रश्नः अपि अस्ति येयं प्रेते विचिकित्सा मनुष्य इति, अर्थात एतत् देहं त्यक्त्वा पुनः अयमात्मा अस्ति नास्ति, अस्ति चेत् देहः तु अत्र तिष्ठति आत्मा कुत्र भवति, गतिः चेत् कुत्र गच्छति, गत्वा पुनः किं, पुनर्जन्मादि विषये। एवं एकेन प्रश्नेन आत्मानमधिकृत्य देहमधिकृत्य ईश्वरमधिकृत्य सर्वेषामपि समाधानं भवति। अतः यथा प्रश्नः तथा तस्य प्रश्नस्य उत्तरमपि अपेक्षितं भवति। एवं उत्तरस्य आरम्भः तस्मात् पूर्वं यमराजः वदति एकं तु सर्वैः एतद् अवगन्तव्यम्। किं तद्? देहस्य नाशः अस्ति। नाशः अस्ति इत्युक्ते एतदेकम् उक्तं चेत् सर्वम् अवगन्तव्यम्। उत्पत्तिरपि देहस्य, विकाराः अपि देहान्तर्गताः एव। स्थौल्यं देहस्य, कृशत्वं देहस्य, कृष्णत्वं देहस्य, गौरत्वं देहस्य, अंधत्वं देहस्य, बधिरत्वं देहस्य, अर्थात तस्य एव देहस्य नाशः अस्ति। यस्य देहस्य इदानीं विद्यमानता इति अस्माभिः अनुभूयते। परं देहं त्यक्त्वा इत्युक्ते मरणम् इति यत् प्रसिद्धं पदमस्ति, मरणं प्राप्य इति वदामः चेत् तत्र आत्मनः मरणं तु नास्ति एव। मरणम् इति पदस्य सम्बन्धः विवेकेन विचारेण देहेन सह एव गच्छति। अतः एतत् प्रथमं सर्वैः स्मरणीयम्। एतस्मिन् देहे विद्यमानः अयम् आत्मा, अतः अहम् इति व्यवहारः क्रियते। एतस्य देहस्य नाशादिकं सर्वं सम्भवति। देहनाशे सति अपि आत्मनः नाशः तु नास्ति। देहः हन्यमानः अस्ति। हन्यमानः अर्थात एतस्य देहस्य हननं संभवति, शक्यते, परन्तु आत्मा हन्यमानः नास्ति। आत्मनः हननं न शक्यते। हन्यमाने शरीरे अपि न हन्यते इति दर्शितम्। इदानीम् एतद् यद् दर्शितं तस्मिन् विषये अग्रे कर्तव्यं भवति। विवेकी सर्वदा मुक्तः पूर्वतो नास्ति कर्तृता। अत्र विपश्चित् शब्दः अस्ति खलु। विपश्चित् विवेकी आत्मा, विवेकी आत्मा, विवेकवान् पुरुषः। विवेकी सर्वदा मुक्तः पूर्वतो नास्ति कर्तृता। यः विवेकी अस्ति सः सर्वदा मुक्तः एव अस्ति।
कुर्वन्नपि सह न किमपि करोति। अलेपवादमाश्रित्य, अलेपवादमाश्रित्य अर्थात आत्मा न कुत्रचित् लेपायमानः भवति। अलेपवादमाश्रित्य श्रीकृष्ण जनकौ यथा यथा श्रीकृष्णः स्व अवतार काले सर्वाणि कार्याणि महाभारत युद्धादिकं सर्वमपि सम्पादितवान्। सर्वाणि कर्माणि अभवन्, परन्तु परमात्मा श्रीकृष्णः स्वयं तैः कर्मभिः लिप्तः नाभूत्। जनकौ जनकश्च यथा जनकः इत्यादि उदाहरणानि सन्ति। तमेव अंशम् इदानीं सम्यक्तया वक्तव्यम् इति धिया अग्रे ग्रन्थस्य आरम्भः अस्ति। अर्थात् नैव किंचित करोमि इति युक्तो मन्येत तत्त्ववित्। भगवद्गीतायां यथा उक्तं, यः तत्त्ववित् युक्तः योगी विद्वान् अस्ति विपश्चित् सः किं चिन्तयति, अर्थात् तस्य विवेकतः धिया का बुद्धि उत्पद्यते, अहं नैव किंचित करोमि, यत्किमपि जायमानमस्ति सर्वं गुणस्तरे देहस्तरे इति। एवं हनन क्रियाः अर्थात हनन क्रियादिकं सर्वं हननादिकं सर्वं हनन क्रियामधिकृत्य आत्मनि कर्तृत्वादि सर्वथा निषेधः क्रियते इत्यर्थः। वयं कदाचित् अस्माकं मनसि प्रश्नः भवितुमर्हति, शास्त्रस्य उपदेशः, शास्त्रे आत्मनः उपदेशः आरम्भे एव मरणं मारणं मरणं मारणम् इति किमर्थम्? अन्यानि अपि उदाहरणानि सन्ति खलु, वक्तुं शक्यते। कर्तृत्वं नास्ति इति वक्तव्यं खलु, कर्तृत्वं नास्ति, आत्मा सदा वर्तते इति वक्तव्यं खलु। अन्यानि उदाहरणानि अपि भवितुमर्हन्ति। मरणं मारणमेव, तथा एव किमर्थम् आरम्भः? इदानीम् अत्र एतस्मिन् प्रकरणे आचार्यः कः अस्ति? यमराजः। यमराजस्य कार्यं किम्? सर्वेषां प्राणहरणं। तस्य एतदेव कार्यमस्ति। अतः यस्य यत् कार्यं तस्य कृते तदेव प्रसिद्धम्। तात्पर्यं किं? यमराजस्य तु कार्यमेव प्राणहरणम्। यमराजः प्राणहरणं कुर्वन्नपि स्वयं न किमपि करोति, अर्थात अहं नैव किंचित करोमि इति मन्यते, इति जानाति, इति अवबुध्यते इत्येव तस्य तत्त्वज्ञानस्य परिणामः अस्ति, फलमस्ति। अहं किमपि कुर्वन्नास्मि इति। अतः सः एतद् उदाहरणं यद् ददाति तेन उदाहरणेन प्रथमम् एतदेव साधयति। यः कश्चन अस्मासु, वयं ये केपि उपनिषत् श्रवणं कुर्वन्तः स्म, इत्युक्ते यमराजस्य पुरतः नचिकेतः अस्ति। नचिकेतसं प्रति यमराजः वदति, पश्यतु अहम् एवम् एतदात्मज्ञानं प्राप्य भवानपि एवमेव भविष्यति इत्यर्थः। ये केपि सम्यक्तया सुष्ठुतया आत्मानम् अवगच्छन्ति, आत्मज्ञानं प्राप्नुवन्ति, तेषाम् एषा एव स्थितिः भविता, अर्थात कुर्वन्नपि न किमपि करोति इत्यर्थः। एवम् एतदर्थम् एव सूचयितुमत्र एतस्य अग्रिममन्त्रस्य आरम्भः अस्ति। एकवारं मन्त्रस्य तस्मात् पूर्वम् अर्धं वाक्यमस्ति, संगतिवाक्यं भाष्ये पश्यामः। एवं भूतमपि आत्मानम् एवं मात्रात्मदृष्टिः
एवं भूतमपि आत्मानम्। एवं भूतम अर्थात इत्थं भूतम अर्थात पूर्व मंत्रे सूचितम न हन्यते हन्यमाने शरीरे। हन्यमाने शरीरे एतस्मिन् हन्यमाने शरीरे विद्यमानः आत्मा शरीरस्य हननं भवति चेदपि आत्मनः कर्तनं हननं वा न भवति। एवं भूतमपि आत्मानम् अर्थात आत्मा एवं भूतः एतादृशः आत्मा एतादृशमपि आत्मानं शरीरमात्र दृष्टिः। आत्मनः स्वरूपं कीदृशमस्ति? देहस्य हननं संभवति, आत्मनः हननं न संभवति। अर्थात आत्मा देहात् पृथक्। यदि देहः एव आत्मा अस्ति, देहस्य हननं संभवति, तर्हि आत्मनः हननं न संभवति इति कथं वक्तुं शक्यते? एकं यथा वार्तकी अस्ति, रक्तफलं टोमेटो। एकं टोमेटो स्वीकरोति, कर्तनं करोति, अनन्तरं वक्तुं शक्यते टोमेटो कर्तनं क्रियते चेदपि टोमेटो कर्तनं न भवति, वक्तुं शक्यते। देहः एव आत्मा चेत् देहस्य मरणं संभवति चेत् आत्मनः मरणं न संभवति इति कथं वक्तुं शक्यते? तदा एव वक्तुं शक्यते यदा आत्मा देहात् पृथक् अस्ति इति। अतः आत्मा देहात् पृथक् एव इति एतस्य तात्पर्यम्। एवम् अस्ति चेदपि यदि अस्माकं बोधः देहमधिकृत्य अस्ति, अहममुकः अहममुका वा अहमिति देहमधिकृत्य यदि अहम अहमिति प्रयोगः अस्ति चेत् शरीरमात्र दृष्टिः तस्य, अर्थात आत्मनि तस्य दृष्टिः नास्त्येव। दृष्टिः कुत्र अस्ति? शरीरमात्रे एव अस्ति। यदि आत्मनि दृष्टिः भवति तर्हि शरीरम् आत्मा इत्यनयोः अन्तरमपि सः अवगच्छति एव। एवं चेत् सः किं चिन्तयति? तस्य कः परिणामः इति मंत्रद्वारा सूच्यते। हन्ता चेन्मन्यते हन्तुम् हन्ताचेन्मन्यते हन्तुम् हतश्चेन्मन्यते हतम् मन्यते हतम् उभौ तौ न विजानीतो तौ न विजानीतो नायं हन्ति न हन्यते। नायं हन्ति न हन्यते हन्ताचेन्मन्यते हन्तुम् मन्यते हतश्चेन्मन्यते हतम् मनीतो विजानीतो हन्ति न हन्यते। हन्ता चेत् मन्यते हन्तुम् हतश्चेत् मन्यते हतम् उभौ तौ न विजानीतः न अयं हन्ति न हन्यते। अन्वयं पश्यामः। हन्ता हन्तुं मन्यते, हन्ता हन्तुं मन्यते चेत् हतश्च हतं मन्यते चेत् तौ उभौ न विजानीतः अयं न हन्ति न हन्यते इति अन्वयः।
पदार्थं पश्यामः एकवारं प्रतिपदं कः अर्थः इति अन्वयक्रमानुसारेण हन्ता हन्ता इत्युक्ते हननकर्ता अर्थात हननम इति क्रिया अस्ति हननम इति क्रियायाः कर्ता हन्ता हन्ता हन्तुं मन्यते चेत् हन्तुम् अर्थात हननं कर्तुं मारयितुं मन्यते अवबुध्यते एवं चिन्त्यते चेत चेत अर्थात तर्हि यदि तर्हि चेत नो चेत इति प्रयोगः क्रियते अस्माभिः चेत नो चेत यदि तर्हि चेत अर्थात यदि मन्यते तर्हि इति चेत इत्यस्य अर्थः अस्ति यदि हन्ता हनन क्रियायाः कर्ता हन्तुम् अहं हननं करिष्यामि इति मन्यते चेत् हतश्च हतं मन्यते चेत् यः हतः मृतः सः अपि अहं मृतः इति मन्यते चेत् अर्थात हनन क्रियायाः कर्म हनन क्रियायाः कर्ता हन्ता हनन क्रियायाः कर्म हननम् अतः हतम इति मन्यते चेत् हतम हतम अर्थात अहम हतः इति मन्यते चेत् अवबुध्यते चेत् तौ उभौ तौ तौ इति सर्वनाम शब्दः अस्ति उभौ अपि सर्वनाम शब्दः अस्ति द्वौ अपि अत्र विशेषण विशेष्य रूपेण स्तः द्वौ अपि सर्वनाम शब्दौ तत्र तौ इति विशेषणम् उभौ इति विशेष्यम् तौ उभौ अर्थात मंतारौ एवं मंतारौ यः हन्ता इति मन्यते यः हतः इति मन्यते तौ उभौ इति हन्तारौ न विजानीतः वस्तुतः न जानन्ति न विजानीतः न जानन्ति इत्यर्थः किम अयम अयम अर्थात अयम आत्मा न हन्ति अर्थात हनन क्रियायाः कर्ता न भवति न च हन्यते न च हनन क्रियायाः कर्म भवति अर्थात कश्चन एतमात्मानं मारयति इति तथापि नास्ति न हन्यते अयमात्मा न केनचित् हन्यते इति कर्मवाच्यम् अयमात्मा न हन्यते अर्थात कश्चन न हन्ति न मारयति अन्यस्य कस्यचित् अपि हनन क्रियायाः कर्म अयं न भवति तात्पर्यं किम् अयमात्मा न तु कस्यचित् हननं करोति अर्थात हनन क्रियायाः कर्ता न भवति न च कस्यचित् अन्यः एतमात्मानं हन्तुं शक्नोति अर्थात कस्यचित् अन्यस्य एषः आत्मा हनन कर्म अपि न भवति हननस्य कर्म अपि न भवति न च हनन क्रियायाः कर्ता न च हनन क्रियायाः कर्म विषयः भवति तथापि यदि कश्चन एवं चिन्तयति अहं मृतः अरे रे मम तु मरणं भविष्यति अहं मरणं प्राप्स्यामि एषः मां मारयिष्यति एव अथवा अहं भवन्तं न त्यजामि अहं मारयिष्यामि भवान् कुत्र गमिष्यति अहं पश्यामि अहं भवतः जीवनं समापयामि इत्यादि रीत्या अपि यदि कश्चन चिन्तयति एतत् चिन्तनं केवलम् एतावदेव नास्ति
एतत्तु हननमधिकृत्य अस्ति। चिन्ता मास्तु, अहं भवतः रक्षणं करिष्यामि, भवतः पालनं करिष्यामि, भवतः पोषणं करिष्यामि, भवतः सर्वमपि अहं करिष्यामि, भवतः कृते उद्योगं दास्यामि, दापयिष्यामि, धनं दास्यामि, भोजनं दास्यामि। एवमपि चिन्तयति चेत् सः अपि आत्मानं न जानाति। देहस्य रक्षणं कर्तुं शक्यते, देहविषये चिन्तनं कर्तुं शक्यते। आत्मा न तु असुरक्षितः, आत्मा न च दुष्टः, आत्मा न च शत्रुः। आत्मा शत्रुः नास्ति चेत् मित्रम् इत्यपि वक्तुं न शक्यते। शत्रुमित्रमिति व्यवहारदृष्ट्या अस्ति। आत्मा स्वयं व्यवहारी अपि नास्ति, व्यवहारमपि आत्मा स्वयं न करोति। परन्तु शत्रुता, मित्रता, व्यवहारः सर्वमपि तस्माद् आत्मनः एव सम्भवति इति सत्यमस्ति। अतः आत्मनः सम्यक् अवबोधः आवश्यकः अस्ति इति एतस्य मन्त्रस्य विशिष्टं विशेषतात्पर्यमस्ति। एकवारं भाष्यं पश्यामः। शरीरमात्रात्मदृष्टिः इति तदनन्तरमस्ति हन्ता। एवं शरीरमेव आत्मा, शरीरमात्रात्म इति शब्दः। शरीरमात्रम् एव आत्मा यस्य इति, अर्थात शरीरमात्रमेव आत्मा इति दृष्टिः यस्य सः शरीरमात्रात्मदृष्टिः। बहुव्रीहि समासः अस्ति। अर्थात शरीरमात्रम् एव आत्मा इति तस्य दृष्टिः अस्ति। एतादृशः यः द्रष्टा सः किं मन्यते? सः एव मन्यते अहं हतः, अहं हनिष्यामि इत्यादि मनन्तस्येव। अतः तमधिकृत्येव हन्ता इति मन्त्रस्य प्रथमं पदमस्ति। हन्ता उच्चारणं कुर्मः। हन्ता चेत् यदि, यदि मन्यते मन्यते इति चिन्तयति हन्तुं हनिष्यामि एनमिति। हन्तुं हनिष्यामि इति यः अपि अन्यः यः अपि अन्यः हतः अतः सः अपि चेत् मन्यते चेत् मन्यते हतम् आत्मानं हतम् आत्मानं अतः अहम् इति अतः उभौ अपि तौ उभौ अपि न विजानीतः न विजानीतः विजानीतः आत्मानं आत्मानं यतः न अयं हन्ति यतः न अयं हन्ति अविक्रियत्वादात्मनः तथा न हन्यते न हन्यते आकाशवदविक्रियत्वादेव आकाशवदविक्रियत्वादेव अतः अतः अनात्मज्ञविषयः एव धर्माधर्मादिलक्षणः संसारः
अनात्मज्ञ विषय एवादिलक्षणः संसार न ब्रह्मज्ञस्य ब्रह्मज्ञस्य श्रुति प्रामाण्यात् न्यायाच धर्माधर्माद्यनुपपत्तेः श्रुतिप्रामाण्याच धर्मधर्माद्यनुपपत्तेः हंता चेत चेत अर्थात यदि, मन्यते अर्थात चिंतयति, यदि शरीर मात्रमेव आत्मा एवं यस्य दृष्टिः अस्ति सः एवं चिंतयेत्। परम एवं यदि सः चिंतयति, एवं चिंतयेत चेत, यदि मन्यते यदि चिंतयति, किं चिंतयति? हन्तुम हनिष्यामि एनमिति। एवं यदि कश्चन चिंतयति अहम एनं हनिष्यामि, एनं मारयिष्यामि इति कश्चन यदि चिंतयति, तर्हि अपरः अपि यः अपि अन्यः, अर्थात अहमस्मि मम पुरतः मम शत्रुः अथवा कश्चन इति चिन्तयतु। अहम किं चिन्तयामि? अहम एतं मारयामि इति अथवा मारयिष्यामि। सः यः पुरतः अस्ति सः किं चिन्तयति? मम शरीरं शस्त्रम् अथवा हस्ते भुशुण्डिं खड्गं वा दृष्ट्वा सः किं चिन्तयति? अहं निश्चयेन अद्य मरणं प्राप्स्यामि, एषः मां मारयिष्यति एव, अहं मरिष्यामि एव, एषः मां हनिष्यति इति चिन्तयति। अतः मम एतद् हन्तृत्वचिन्तनं तस्य अपि हननं भविष्यति, अर्थात हतः इति हतत्वचिन्तनम्। एतद्द्वयमपि एतयोः अनयोः यद् विद्यते इत्युक्ते अन्यः अपि यः हतः इति चिन्तयति सः अपि चेत मन्यते चेत एवं चिन्तयति चेत किं चिन्तयति? आत्मानं हतमिति चिन्तयति, स्वात्मानम् अर्थात स्वविषये तस्य चिन्तनं किमस्ति? अहं हतः इति, हतः अहमिति चिन्तनं चेत उभौ अपि तौ न विजानीतः। एतौ द्वौ अपि अर्थात एवं प्रकारेण चिन्तयतः द्वौ अपि न जानीतः, आत्मानं न अवगच्छतः, आत्मनः अवगमनं तयोः नास्त्येव इत्यर्थः। न विजानीतः किं? स्वम् आत्मानं, स्वात्मानं, स्वस्य यस्य हननमिति चिन्तयन्ति तम् आत्मानं न विजानीतः। न विजानीतः इत्युक्ते यतः अयम् आत्मा न हन्ति, न अयं हन्ति। किमर्थम्? अविक्रियत्वात् आत्मनः, अर्थात आत्मा स्वयं अविक्रियः, तस्मात् आत्मनः अविक्रियत्वात् न अयमात्मा हन्ति, स्वयं अविकारी अस्ति। एतस्मिन् आत्मनि न कश्चन विकारः, विकारः नास्ति चेत् हननमपि कथं करोति? अविक्रियस्वरूपत्वात् आत्मना स्वयं अविक्रियस्वरूपः अस्ति, तस्मात् एतस्मिन् आत्मनि क्रिया नास्ति। क्रिया अस्ति चेत् हननं, गमनं, आगमनं, कथनं अथवा या कापि क्रिया यत्किमपि कर्म तत्संभवति। स्वयं अविकारी चेत् स्वस्मिन् क्रिया नास्ति, अक्रियः अस्ति, अविक्रियः अस्ति, न तु किमपि प्राप्तव्यं, न च किमपि स्वीकरणीयं, न च किमपि तादृशं किमपि एतस्मिन् न संभवति एव।
अविक्रियत्वात् अक्रियत्वात् पूर्णत्वात् न किमपि प्राप्तव्यम् अविक्रियत्वात् न च किमपि परिवर्तनम् अत्र तथा च अक्रियत्वात् न च कापि क्रिया न च किमपि प्राप्तव्यम् अर्थात् कर्म नास्ति कर्म एव प्राप्तुं क्रियायाः फलमस्ति न च किमपि कर्म नास्ति प्राप्तव्यं नास्ति किमर्थं कापि आवश्यकता नास्ति पूर्णत्वात् पूर्णः अस्ति स्वयं पूर्णः चेत् किम् आवश्यकम् एवं अविक्रियात्मस्वरूपत्वात् तथा न हन्यते तदपि किमपि आकाशवत् अविक्रियत्वादेव यथा आकाशः अविक्रियः अस्ति आकाशे अपि कः विकारः न कोऽपि विकारः आकाशस्य स्वस्य विकारः भवति इति चिन्तयामश्चेत् का स्थितिः भवेत् आकाशस्य स्वस्य यदि विकारः भवति तर्हि आकाशे विद्यमानं किमपि न तिष्ठति नष्टं भवति यथा कश्चन पदार्थः अस्ति तस्मिन् विकारः भवति यदि विकारः भवति तर्हि तस्मिन् पदार्थे यदि किमपि स्थापितं चेत् तत् कथं तिष्ठति बहु सामान्यम् उदाहरणं स्वीकुर्मः एकम् आलुकम् अस्ति स्थापितं गच्छता कालेन तस्मिन् अंकुरम् आगच्छति विकारः अस्ति खलु अंकुरम् आगतं चेत् तस्य शाकं कर्तुं शक्यते करोति चेदपि आलुकस्य टेस्ट् अस्ति नास्ति जगतः सर्वमपि पदार्थं स्वीकुर्मः द्वितीयम् उदाहरणं हिमः अस्ति हिमखण्डः महती एका हिमशिला स्वीकृता शिला स्वीकृता तत्र शय्या निर्माणं कुर्मः तस्मिन् विकारः संभवति वा न संभवति विकारः संभवति हिमः द्रवीभूतः भवति अनन्तरं अधस्तात् यथा यथा शनैः शनैः हिमः द्रवीभूयते द्रवत्वं प्राप्नोति शिला चलनं करोति शिला गमनं करोति गच्छति जलं भवति अतः जलेन सह उपरि हिमः अस्ति अधः जलं जायमानं शनैः शनैः गच्छति शय्या कुत्र तिष्ठति विकारः अस्ति चेत् तस्मिन् विकारे अतः तत्र किमपि कर्तुमपि शक्यते विकारः चेत् विकारः नास्ति चेत् कथं कर्तुं शक्यते एवं सामान्यानि उदाहरणानि स्वीकृत्य चिन्तयामः चेत् आकाशे यदि विकारः स्यात् तर्हि अस्माकं पृथिव्याः अन्य नक्षत्राणां ग्रहाणां स्थितिः कथं भवति आकाशः नष्टः चेत् किं तिष्ठति सर्वे नष्टाः भवन्ति पदार्थाः ग्रहादिकं सर्वं नष्टं भवति अतः आकाशः स्वयं अविक्रियः अस्ति तस्मिन् अविक्रिये आकाशे खड्गं स्वीकृत्य यावदपि भञ्जनं करोतु चालयतु किं भविष्यति आकाशस्य कर्तनं न संभवति अस्त्रप्रहारेण शस्त्रप्रहारेण अपि आकाशस्य विनाशः न संभवति यथा आकाशः तद्वत् एव आकाशः यथा स्वयं अविक्रियः तद्वत् एव आत्मापि आत्मा तु आकाशादपेक्षया अपि सूक्ष्मम् आकाशः सूक्ष्मः आत्मा सुसूक्ष्मः सुसूक्ष्मं ब्रह्म इति उच्यते आकाशात् अपि आकाशस्य अपेक्षया अपि अधिकं सूक्ष्ममस्ति आत्मतत्त्वम् अतः अविक्रिय आत्मतत्त्वस्य तस्मिन् न कश्चन अपि विकारः
मरणं मारणम् इत्यादिकं किमपि न संभवति इत्यर्थः। अतः एतस्मात् कारणात् इत्युक्ते एतेन तत्त्वज्ञानेन किम् अवगन्तव्यं भवति इति तात्पर्यं सूचयति आचार्यः अथवा श्रुतिः माता। अनात्मज्ञ विषयः एव संसारः। अयं संसारः कस्य विषयः? यः आत्मानं न जानाति सः अनात्मज्ञः। आत्मानं जानाति चेत् आत्मज्ञः, आत्मानं न जानाति चेत् अनात्मज्ञः। अर्थात अनात्मानं जानाति अनात्मज्ञः, आत्मानं न जानाति इत्यर्थः। एवं तस्य कृते एव संसारः। संसारः इत्युक्ते जन्म मरणं। जन्म चेत् पुनः अपक्षय अपचय उपचय वर्धनम् अर्थात वृद्धिः, तस्य पुनः नाशः मरणम् एतत् सर्वं संसारस्यैव लक्षणं। संसारधर्मः धर्माधर्मादिलक्षणः संसारः। अयं संसारः कीदृशः अस्ति? धर्माधर्मादिलक्षणः अस्ति। अर्थात् एतस्य संसारस्य स्वरूपं धर्म अधर्म स्वरूपम् अस्ति। धर्माधर्म अर्थात् पाप पुण्यं पुण्यपापम् इति। पुण्यमिति धर्म धर्मरूपं, पापमिति अधर्मरूपम्। अर्थात् पुण्यपाप प्राप्ति कथं भवति? कर्मण इत्युक्ते संसारस्य स्वरूपं किमस्ति? कर्म द्वारा उत्पद्यते इति संसारस्य स्वरूपम् अस्ति। यथा कर्म तदनुसारम्। एवं धर्माधर्मादिलक्षणः अयं संसारः कस्य विषयः? अनात्मज्ञस्य विषयः, न तु ब्रह्मज्ञस्य। अर्थात न तो ब्रह्मज्ञस्य धर्माधर्मादिलक्षणः संसारः इत्यर्थः। ब्रह्मज्ञस्य तस्य अग्रे धर्माधर्मादिलक्षणः संसारः इति तत्र अन्वयेन द्रष्टव्यम्। न ब्रह्मज्ञस्य धर्माधर्मादिलक्षणः संसारः, अनात्मज्ञस्य एव धर्माधर्मादिलक्षणः संसारः इति सिद्ध्यते। अर्थात ब्रह्मज्ञः ब्रह्म जानाति इति ब्रह्मज्ञः, ब्रह्म एव आत्मा, आत्मानं जानाति इति आत्मज्ञः ब्रह्मज्ञः। यः आत्मज्ञः ब्रह्मज्ञः अस्ति तस्य अयं धर्माधर्मादिलक्षणः संसारः न भवति। यतः आत्मा स्वयं अविक्रियः अक्रियः अकर्ता अभोक्ता इति आत्मनः स्वरूपम्। इत्यादि स्वरूपं जानाति चेत् कर्माणि सन्ति चेदपि न सन्ति इत्येव भवन्ति। अतः एवं कुतः आनीतं? भवान् यत् वदति कथं वदति, किं प्रमाणं? भगवान् भाष्यकारः वदति श्रुति प्रामाण्यात्। अर्थात श्रुतयः वेदाः एवं आत्मनः विषये वदन्ति। नैकाः श्रुतयः सन्ति, बहवः सन्ति। न्यायाच्च न्यायदृष्ट्या अपि। अर्थात श्रुति प्रामाण्यात् इति वदति चेत् श्रुतिः स्मृतिः पुराणानि एतत् सर्वं सर्वत्र उच्यते। न्यायाच्च न्यायदृष्ट्यापि अर्थात तर्कदृष्ट्या न्यायदृष्ट्या विवेकदृष्ट्या वैचारिकदृष्ट्या अपि एतदेव सिद्ध्यते। अतः तदर्थमेव अत्र उक्तं विवेकी सर्वदा मुक्तः पूर्वतो नास्ति कर्तृता अलेपवादमाश्रित्य श्रीकृष्ण जनकौ यथा इति न्यायः। यथा श्रीकृष्णः यथा जनकः इति प्रसिद्धम् उदाहरणम्। एतयोः द्वयोः जीवनं पश्यतु। एतयोः द्वयोः जीवने ब्रह्मज्ञानम् आत्मज्ञानम् इत्यस्मात् कारणात् किमपि कुर्वन्तः अपि न किमपि कृतवन्तः, सर्वमपि
केवलं बाह्य रूपेण दृश्यते अर्थात यद् दृश्यते तथापि न च इत्युक्ते तैः कर्मभिः किंचिदपि आसक्तिः लेप्यं नास्त्येव न आसीदेव इति तात्पर्यम् इति न्यायाच्च एवं विचारेण एतत् स्पष्टं भवति ज्ञायते इत्यर्थः। एवं अग्रिम मंत्रस्य एकवारं संगतिं पश्यामः। आहत्य प्रश्नः कः संभवति? यः एवं चिन्तयति अर्थात हन्ता इति चिन्तयति, हन्ता इति उपलक्षणमस्ति। हन्ता, कर्ता, गन्ता, भोक्ता, द्रष्टा, ज्ञाता, विज्ञाता, ध्याता इति सर्वत्र अस्माभिः चिन्तनीयम्। यत्किमपि दृश्यते अतः यद्दृश्यं तस्य दृश्यस्य अहं द्रष्टा। यत्किमपि अनुभूयते अनुभवः तस्य अनुभवस्य अहम् अनुभविता। यत्किमपि कर्म मत्तः सम्पाद्यते तस्य कर्मणः अहं कर्ता। यत्किमपि फलं तस्य कर्मणः प्राप्यते प्राप्तं यत् फलं तस्य फलस्य अहं भोक्ता। आहत्य कर्तृत्वं भोक्तृत्वं द्रष्टृत्वं इत्यादि एतत् सर्वं यदस्ति तत् सर्वं स्वीकृत्य अस्माकं व्यवहारः अस्ति खलु। वयं स्वस्य जीवने एव चिन्तयामः वयं कथं स्वात्मानम् अवगच्छामः। अहममुकः मम नाम, अहममुकः मम नाम, मम गृहं मम परिवारः मम जन्म किमपि पश्यामः चेत् तत्र सर्वत्र स्पष्टतया दृश्यते। तथैव कर्ता भोक्ता अपि अहं करोमि अहं गच्छामि, कः वदति अहं वदामि, कः पाठयति अहं पठामि, कः पठति अहं पठामि, सर्वोपि व्यवहारः ततः एव अस्ति। एवं संसारे सर्वेषामपि एषः व्यवहारः अस्ति। इत्युक्ते वयं सर्वे अज्ञानिनः एव खलु। अस्माकं जन्म अस्माकम् उत्पत्तिः इति वयं नास्ति न चिन्तयामः चेत् अस्माकं जन्मदिनस्य आचरणं कुतः भवति? न केवलम् अस्माकं जन्मदिनस्य आचरणं, न्यू इयर् आचरणमपि क्रियते खलु, नववर्षस्य आचरणं भवति। सर्वविध आचरणं पश्यामः चेत् तत् एतस्माद् अहङ्कारादेव सम्भवति। एवं चेत् ज्ञानं कथं भविष्यति? अतः एतस्य ज्ञानस्य साधनं किं, स्वरूपं किम् इति सर्वं दर्शनीयं खलु, इति सर्वं वक्तव्यं खलु। एतदर्थम् इत्युक्ते कथं पुनः सः आत्मानम् अथवा अहम् आत्मानं जानीयाम। अर्थात हन्ता मन्यते चेत्, हतं मन्यते चेत् आत्मानं तु न जानाति न जानामि तर्हि कथम् आत्मज्ञानं भवेत् इति प्रश्नः, इति संशयः चेत् केन साधनेन भवेत् इति प्रश्नः चेत् तस्य उत्तरम् अग्रिममन्त्रद्वारा दीयते। मन्त्रं पश्यामः। तस्मात् पूर्वम् अत्र अन्या संगतिः एका किञ्चित् अस्ति। कथं पुनरात्मानं जानाति इति उच्यते। कथं पुनरात्मानं जानाति इति कथं पुनः अर्थात एवं चेत
आत्मानं कथं जानाति? कथं पुनः इत्युक्ते हन्ता मन्यते चेत्, हतं मन्यते चेत् आत्मज्ञानं नास्ति। तर्हि आत्मज्ञानं कथं भवति? कथम आत्मानं जानाति इति उच्यते। उच्यते उच्यते इत्यस्य अर्थः कः अस्ति? अत्र अणोरणीयान् इति पदारम्भः अस्ति। तर्हि कथम् उच्यते? आत्मा अणीयम् इति उक्तम्। अणीयः इति अणीयस्त्वात् अथवा महीयस्त्वात् एतस्य अपि सर्वस्य अधिष्ठानम् आत्मा एव। आत्मा एव सुसूक्ष्मम्, आत्मा एव महत् इति सर्वं यदुच्यते तस्य तात्पर्यं किमस्ति? आत्मा एव सुसूक्ष्मस्य अथवा सुसूक्ष्मतायाः अथवा बृहत्वस्य च अधिष्ठानं यदस्ति तदात्मा एव अस्ति इति स्वरूपं सूचयितुम्। पुनः अत्र आत्मनः विषये एव आत्मनः ज्ञानं कथं भवति? अकामत्वात्, अर्थात निष्कामता अस्ति चेतेव आत्मनः बोधः संभवति इति साधनमपि उच्यते। अतः उच्यते एतस्य अर्थः अस्ति आत्मनः स्वरूप विषये अनन्तरम् आत्मनः बोधः कथं भवेत् तत् साधन विषये उच्यते इति तात्पर्यम् इति संगतिः अस्ति। मंत्रं पश्यामः। अणोरणीयान् महतो महीयान् आत्मास्य जन्तोर्निहितो गुहायाम् तमक्रतुः पश्यति वीतशोको धातु प्रसादान् महिमानमात्मनः अणोः अणीयान् महतः महीयान् आत्मा अस्य जन्तोः निहितः गुहायाम् तम् अक्रतुः पश्यति वीतशोकः धातु प्रसादात् महिमानम् आत्मनः इति पदच्छेदः। अन्वयं पश्यामः। अणोः अणीयान् महतः महीयान् आत्मा अस्य जन्तोः गुहायां निहितः अक्रतुः धातु प्रसादात् तम आत्मनः महिमानं पश्यति वीतशोकः इन्टू ब्रैकेट भवति इति अध्याहारः करणीयः। यतः आत्मसाक्षात्कारानन्तरमेव आत्मज्ञानानन्तरमेव शोकमोह निवृत्तिः अस्ति।
अतः अक्रतुः धातु प्रसादात् आत्मनः तं महिमानं पश्यति आत्मसाक्षात्करोति ततः वीतशोकः भवति इत्यर्थः। एवं अन्वयक्रमः अस्ति। अणोः अणीयान् एकमेकं पदार्थम् एकवारं पश्यामः। अणोः अणीयान् अणोः इति अणु अपेक्षया अपि अणोः पंचम्यन्तं षष्ठ्यन्तं एकवचनम् अणोः अर्थात अणु शब्दात् अणोः अणोः अणीयान् अणुरपेक्षया अपि अधिकम् अणुः सूक्ष्मम् इति अणोः अणीयान् महतः महीयान् अर्थात महतः तदपि षष्ठ्यन्तं यद् महान् अस्ति महदस्ति बृहत् अस्ति तदपेक्षया अपि महान् महीयान् इतोपि महत् किं तद आत्मा आत्मा अणुरपेक्षया अपि अत्यन्तमणु बृहदपेक्षया अपि अत्यन्तं बृहत् अर्थात मनुष्याणाम् अस्माकं सर्वेषां बुद्धौ सूक्ष्मत्वस्य सूक्ष्मम् इत्यस्य यावानपि परिमाणः अर्थात यावती अपि कल्पना अस्ति ततोपि अधिकं सूक्ष्मम् इत्युक्ते अस्माकं साइंस अथवा अस्माकं साइंटिस्ट एते सर्वे सूक्ष्मम् इत्यस्य यावत् अपि बोधम् अवगच्छन्ति ततोपि सूक्ष्ममेव अस्ति इत्युक्ते आत्मनः स्वरूपम् एवं कस्मिन् अपि सूक्ष्मयन्त्रे अवगन्तुं न शक्यते इत्यर्थः। तथैव महतः महीयान् अपि अस्ति। महतः महीयान् तथैव अयमात्मा कुत्र इति उच्यते जन्तोः अस्य जन्तोः प्राणिनः गुहायां निहितः अर्थात सर्वजीवानां सर्वप्राणिनां बुद्धिगुहायाम् अस्ति। एवं एतद् ज्ञानम् एतदस्ति स्वरूपम् आत्मनः। पुनः एष आत्मा कथं प्राप्यते धातु प्रसादात् प्राप्यते अर्थात इंद्रियादीनां कृपया तेषां प्रसादेन प्राप्यते। एवं आत्मनः यदि अवबोधः भवति धातु प्रसादात् आत्मज्ञानं भवति आत्मनः महिमानम् अवगच्छति अहं कः इति मम स्वरूपं यदा अहम् अवगच्छामि तदा जन्म मृत्यु इत्यादि सर्वेपि शोकमोहादयः निर्गच्छन्ति इति मंत्रस्य तात्पर्यमस्ति। विशेषम् अनन्तरं पश्यामः। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादात् पूर्णमेवावशिष्यते। ओम शांति शांति शांतिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम। धन्यवादः महोदय। वसन्ता भगिन्याः गृहतः बहुशब्दः आगच्छति। धन्यवादः स्वामी। धन्यवादः स्वामीजी।